नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकि रामायणम् आरण्यकाण्डं 50 सर्गः। जटायुरभियोगः। तं शब्दम् अवसुप्तस्तु जटायुरथ शुश्रुवे निरीक्ष्य रावणं क्षिप्रं वैदेहीं च ददर्श सः। ततः पर्वतकूटाभः तीक्ष्णतुण्डखगोत्तमः वनस्पतिगदः श्रीमान् व्याजहार शुभां गिरं। दशग्रीवस्थितो धर्मे पुराणे सत्यसंश्रयः। भ्रातस्त्वं निन्दितं कर्म कर्तुं नार्हसि साम्प्रतं। जटायुर्नाम नाम्नाहं गृत्रराजो महाबलः। राजा सर्वस्य लोकस्य महेन्द्रवरुणोपमः। लोकानां च हिते युक्तः रामो दशरथात्मजः। तस्यैषा लोकनाथस्य धर्मपत्नी यशस्विनी। सीता नाम वरारोहा यां त्वं हर्तुमिच्छसि। कथं राजा स्थितो धर्मे परदारान् परामृशेन्। रक्षणीया विशेषेण राजदारा महाबल। निवर्तय मतिं नीचां परदाराभिमर्शनान्। न तत्समाचरेत् धीरः यत्परोऽस्य विगर्हयेत्। यदात्मनस्तथान्येषां दारा रक्षा विपश्चिता। धर्ममर्थं च कामं च शिष्टा शास्त्रेष्वनागतं। व्यवस्यन्ति न राजानः पौलस्त्यकुलनन्दन। राजा धर्मच्च कामच्च द्रव्याणां चोत्तमो निधिः। धर्मः शुभं वा पापं वा राजमूलं प्रवर्तते। पापस्वभावच्च फलः कथं त्वं रक्षसां वर। ऐश्वर्यम् अभिसम्प्राप्तः विमानमिव दुष्कृति। कामं स्वभावो यो यस्व न शक्य परिमार्जितुं। न हि दुष्टात्मनामार्यम् आवसत्यालये चिरं। विषये वा पुरे वा ते यथा रामो महाबलः। नापराध्यति धर्मात्मा कथं तस्यापराध्यसि। यदि शूर्पणखा हेतोः जनस्थानगतः करः। अधिवृत्तो हतः पूर्वं रामेणाक्लिष्टकर्मणा। अत्र ब्रूहि यथा तत्त्वं को रामस्य व्यतिक्रमः। यस्य त्वं लोकनाथस्य भार्यां हृत्वा गमिष्यसि। क्षिप्रं विसृज वैदेहीं मात्वा घोरेण चक्षुषा। दहेद्दहनभूतेन वृत्रं इन्द्राशनिर्यता। सर्पमाशी विषं बत्वा वस्त्रान्तेनावबुध्यसे। ग्रीवायां प्रतिमुक्तं च कालपाशं न पश्यसि। सभारसौम्य भर्तव्यः यो नरं नावसदयेत्। तदन्नमपि भोक्तव्यं जीर्यते यतनामयम्। यत्कृत्वा न भवेत् धर्मः न कीर्तिर्न यशो भुवि। शरीरस्य भवेत् खेदः कस्तत्कर्म समाचरेत्। 60 वर्षसहस्राणि मम जातस्य रावण। पितृपैतामहं राज्यं यतावत् अनुतिष्ठतः। वृद्धोऽहं त्वं युवाधन्वी सशरः कवचीरति। तथाप्यादाय वैदेहीं कुशली न गमिष्यसि। न शक्तस्त्वं बलाद्दर्दुं वैदेही मम पश्यतः। हेतुभिर्न्यायसंयुक्तैः ध्रुवां वेदश्रुतिमिव। युध्यस्व यति शूरोऽसि मुहूर्तं तिष्ठ रावण। शयिष्यसे हतो भूमौ यथा पूर्वं करस्तथा। असकृत्संयुगे येन निहता दैत्यदानवाः। न शिराचीरवासास्त्वां रामो युधि वदिष्यति। किं नु शक्यं मया कर्तुं गतौ दूरं नृपात्मजं। क्षिप्रं त्वं नश्यसे नीच तयोर्भीतो न संशयः। न हि मे जीवमानस्य नयिष्यसि शुभामिमां। सीतां कमलपत्राक्षीं रामस्य महिषीं प्रियां।
अवश्यं तु मया कार्यं प्रियं तस्य महात्मनः जीवितेनापि रामस्य तदा दशरथस्य च तिष्ठ तिष्ठ दशग्रीव मुहूर्तं पश्य रावण युद्धादित्यं प्रदास्यामि यथा प्राणं निशाचर वृन्दादिव फलं त्वां तु पातयेयं रथोत्तमात् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे जटायुरभियोगो नाम 50 सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।